चिदचित् परतत्त्वानां तत्त्वयाथात्म्यवेदिने रामानुजाय मुनये नमो मम गरीयसे। स्वाधीन त्रिविध चेतन अचेतन स्वरूप स्थिति प्रवृत्ति भेदं क्लेश कर्माद्यशेष दोष संस्पृष्टं स्वाभाविक अनवधिकातिशय ज्ञानबलैश्वर्य वीर्य शक्ति तेजः सौशील्य वात्सल्यमार्धवार्जव सौहार्द साम्य कारुण्य माधुर्य गाम्भीर्य औदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक्रम सत्य काम सत्य संकल्प कृतित्व कृतज्ञताढ्य संख्येय कल्याण गुणगणौघमहार्णवम् परब्रह्मभूतम् पुरुषोत्तमम् श्रीरङ्गसायिनम् अस्मत्स्वामिनम् प्रबुद्ध नित्य नियाम्य नित्यदास्यैकरस आत्मस्वभावोऽहम् तदेकानुभवः तदेकप्रियः परिपूर्णम् भगवन्तम् विशदतमानुभवेन निरन्तरमनुभूय तदनुभवजनितानवधिकातिशय प्रीतिकारिताशेषावस्थोचित अशेषशेषतैकरतिरूप नित्य किङ्करो भवानी। स्वात्मनित्य नियाम्य नित्यदास्यैकरस आत्मस्वभाव अनुसन्धान पूर्वक भगवदनवधिकातिशय स्वाम्याद्य किल गुणगणानुभव जनित अनवधिकातिशय प्रीतिकारित शेषावस्थोचित अशेषशेषतैकरतिरूप नित्य कैङ्कर्य प्राप्त्युपाय भूत भक्ति तदुपाय सम्यग् ज्ञान तदुपाय समीचीन क्रिया तदनुगुण सात्विकता आस्तिक्यादि समस्त आत्मगुणविहीनः दुरुत्तरानन्द तद्विपर्यय ज्ञानक्रियानुगुण अनादि पापवासना महार्णवान्तर्निमग्नः तिलतैलवत् दारुवह्निवत् दुर्विवेश त्रिगुण क्षणक्षरण स्वभाव अचेतन प्रकृति व्याप्ति रूप दुरत्यय भगवन्मायातिरोहित स्वप्रकाशः अनाद्य विद्या सञ्चित अनन्त सख्य विसृंसन कर्म पाश प्रग्रथितः अनागत अनन्त काल समीक्षयापि अदृष्ट संतारोपायः निखिल जन्तु जात शरण्य श्रीमन्नारायण तव चरणारविन्द युगलम् चरणमहं प्रपद्ये। एवमवस्थितस्यापि अर्थित्वमात्रेण परमकारुणिको भगवान् स्वानुभव प्रीत्य उपनीत ऐकान्तिक आत्यन्तिक नित्य कैङ्कर्यरतिरूप नित्यदास्यं दास्यतीति विश्वासपूर्वकम् भगवन्तं नित्यकिङ्करतां प्रार्थये। तवानुभूति सम्भूत प्रीतिकारित दासतां देहि मे कृपया नाथ न जाने गतिमन्यथा सर्वावस्थोचिताशेष। शेषतैकरतिस्तव भवेयं पुण्डरीकाक्ष त्वमेव एवं कुरुष्व माम्। एवं भूत तत्त्वया तात्म्यावबोध तदिच्छारहितस्यापि एतदुच्चारणमात्रावलम्बनेन उच्यमानार्थ परमार्थनिष्ठं मे मनः त्वमेव अत्यैव कारय अपार करुणाम्बुधे। अनालोचित विशेष अशेष लोकशरण्य प्रणतार्तिहर आश्रितवात्सल्यैकमहोदधे अनवरत विदित निखिल भूत जात याथात्म्य सत्यकाम सत्यसङ्कल्प आपत्सख काकुत्स श्रीमन्नारायण पुरुषोत्तम श्रीरङ्गनाथ मम नाथ नमोऽस्तु ते। इति श्रीरङ्गगद्यं समाप्तम्।